ॐ गतो विवाजः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः पुण्डरीकाक्ष पुनाद पुण्डरीकाक्ष पुनाद पुनाद पुण्डरीकाक्षः ॐ पवित्रे सो वै षडभ्यौ सवितुर्वः प्रसव उद्पूर्णं छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य जतकामः पूजे तच्छके अम्मा ॐ पृथ्वीति मन्त्रस्य मेरुपृष्ठशीसुतलं छन्दः कूर्मो देवतासने विनियोगः ॐ पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु शासनाम् शिखाबन्धनाम् ॐ ऊर्ध्वकेशि विरूपाक्षि मांसशोणितभोजने तिष्ठ देवि शिखा मध्ये चामुण्डे चापराजिते चिद्रूपिणि महामाये दिव्यतेजः समन्विते तिष्ठ देवि शिखा मध्ये तेजो वृद्धिं कुरुष्व मे यजमान भाले स्वस्ति तिलकम् ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्यक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु चन्दनस्य महत्पुण्यं पवित्रं पापनाशनं आपदां हरते नित्यं लक्ष्मीस्तिष्ठति सर्वदा हरि ओम आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीतास बुद्भिदः देवानो यथा सदमुद्वृधे असन्न प्रायुवो रक्षितात् दिवे दिवे देवानां भद्रासो मतिर्जो यतां देवानागुरातिरभिनो निवर्ततां मा देवानागुं सख्यमुपसेदि मा वयं देवान आयुः प्रतिरन्तु जीवसेतान् पूर्वयानि विदाहो महे वयं भगं मित्रमदितिं दक्षमश्रीधम्म अर्जमणं वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेखजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना श्रेणुतं धिष्ण्याजुवं तमेशानं जगतस्तस्थु कुतपतिं धियं जिन्वमवशेहो महे वयं पूखानो यथा वेदसाम सद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्यक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः वृष्णिमातरः शुभं जावानो विदधे खुजगमयः अग्निजिह्वा मानवः सूरचक्षसो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जतराः स्थिरैरङ्गैस्तुष्टुवाग्मोऽस्तरोभिर्व्यसेमहि देवहितं जदायुः शतमिन्नो शरदो अन्ति देवा जत्रानस्करा जरसन्तनूनां पुत्रासो जत्र पितरो भवन्ति मानो मध्यारेरिघतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः
सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रान्तन्न आसुव ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्य शान्तिर्भवतु सभी देवताओं को प्रणाम करें। ओम सिद्ध बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम सती पुरन्दराभ्यां नमः। ओम मातृपितृचरणकमलेभ्यो नमः। ओम असमतगुरुभ्यो नमः। ओम इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत् कर्म प्रधान देवतायै राजराजेश्वर्यै पराम्बिकायै भगवत्यै श्री गायत्री देव्यै नमः। निर्विघ्नमस्तु गणेशी का स्मरण करें। सुमुखस्यैकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नाशिते साममङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्देवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानि तिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वेश्वरं विष्णु महेश्वरान् सरस्वतीं प्रणौम्यादौ सर्वकार्यार्थसिद्धये। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सिद्धश्रीमन्महागणाधिपतये नमः।